युष्मदस्मत्प्रत्ययगोचरयोः विषयविषयिणोः तमप्रकाशवत् विरुद्धस्वभावयोः इतरेतरभावानुभवत्तौ सिद्धायां तद्धर्माणामपि सुतराम् इतरेतरभावानुभवति इत्यतः अस्मत्प्रत्ययगोचरे विषयिणि चिदात्मके युष्मत्प्रत्ययगोचरस्य विषयस्य तद्धर्माणाञ्च अध्यासः तद्विपर्ययेण विषयिणस्तद्धर्माणाञ्च विषये अध्यासः मिथ्येति भवितुं युक्तम्। तथापि अन्योन्यस्मिन् अन्योन्यात्मकताम् अन्योन्यधर्माश्च अध्यस्य इतरेतर अविवेकेन अत्यन्तविविक्तयोर्धर्मधर्मिणोः मिथ्याज्ञाननिमित्तः सत्यामृते मिथुनीकृत्य अहमिदं ममेदमिति नैसर्गिकोऽयं लोकव्यवहारः इति। अध्यासभाष्यम् इति ग्रन्थभागः आरम्भे अस्ति। इदं स्वतन्त्रं किञ्चित् भाष्यम् इति न, यतः सूत्रस्य खलु भाष्यं कर्तव्यम्। आरम्भे अथातो ब्रह्मजिज्ञासा इति सूत्रमस्ति, तर्हि तस्यैव इदं भाष्यम् इति तु वक्तव्यम्। तर्हि अत्र भाष्यलक्षणम् अस्ति वा न वा इति केचन आक्षिपन्ति। सन्दिह्य भाष्यलक्षणमेव अत्र नास्ति, तस्मात् इदम् असङ्गतम् इत्यादिकम् आक्षिपन्ति। तर्हि अस्माभिः समर्थनीयम् अत्र भाष्यलक्षणमस्ति। भाष्यलक्षणं नाम सूत्रार्थो वर्ण्यते यत्र इत्यादिना यदुक्तं तदेव भाष्यलक्षणं। तर्हि सूत्रेण सूचित एव कश्चन अर्थः अत्र वर्णितः, असङ्गतं न वर्णितं, सङ्गतमेव वर्णितम् इति समर्थनीयमस्ति। तत् प्रथमतः उक्त्वा अनन्तरं पङ्क्त्यर्थयोजनं कुर्मः। अत्र प्रथमतः अध्यासभाष्ये किं विचार्यते इति चिन्तनीयं। तत् नाम्ना एव ज्ञायते अध्यासभाष्यम् इति कथनेन अध्यासः निरूप्यते इति। आत्मानात्मनोः अध्यासः, एवम् अध्यासः भ्रमः। अध्यासः इति तु अस्माकं प्रसिद्धम्। आत्मनः अनात्मनश्च परस्पराध्यासः अत्र भाष्यकारैः समर्थ्यते इति वक्तव्यं। तर्हि अयं समर्थ्यमानः अंशः कथं सूत्रेण सम्बद्धः इति निरूपणीयमस्ति। यदि असम्बद्धं स्यात् तर्हि तस्य निरूपणम् असङ्गतं भविष्यति। तस्मात् तत् प्रथमतः अस्माभिः वक्तव्यम्। अस्तु, सूत्रेण सङ्गतं भवतु, तदानीमपि इदानीं किमर्थं वक्तव्यम् अत्र इत्युक्ते उपोद्घातसङ्गत्या इदं निरूप्यते। एतदंशद्वयम्। उपोद्घातसङ्गतिः इदं तु प्रसिद्धमस्ति भाष्यकाराणां, सर्वत्र तेषां कश्चन उपोद्घातः भवत्येव। अतः उपनिषद्भाष्यादिकं यैः अधीतं तेषां तत्र किमपि नूतनं नास्ति, किञ्चित् उपोद्घातं ते कुर्वन्त्येव। तत्र सर्वत्र यथा तस्य वर्णनं सङ्गतं भवति तद्वदेव अत्रापि सङ्गतं भवति इति निरूपयितुं शक्यते। उपोद्घातो नाम कः? चिन्तां प्रकृतसिद्ध्यर्थाम् उपोद्घातं प्रचक्षते इति अस्ति। प्रकृतस्य सिद्धिः यस्य निरूपणं विना न भवति तद् उपोद्घातसङ्गत्या निरूप्यते इत्येव। तर्हि प्रकृतं किम् इति वक्तव्यं। प्रकृतं नाम किं? प्रकृतं नाम सूत्रेण यदुक्तं तदेव प्रकृतं। सूत्रेण किमुक्तम्? अथातो ब्रह्मजिज्ञासा इति सूत्रं। तेन सूत्रेण किमुक्तम्? अथ साधनचतुष्टयसम्पत्त्यनन्तरम् अतः साधनचतुष्टयस्य सम्पन्नत्वादेव अथवा प्रकारान्तरेण मोक्षस्य असम्पद्यमानत्वादेव, कर्मणा मोक्षस्य असम्पद्यमानत्वादेव ब्रह्मजिज्ञासा कर्तव्या, ब्रह्मविचारः कर्तव्यः इति सूत्रेण साक्षात् उच्यमानः अर्थः। इदमेव सूत्रेण उच्यते, ब्रह्मविचारः कर्तव्यः। केन? साधनचतुष्टय सम्पन्नेन ब्रह्मविचारः कर्तव्यः मोक्षाय।
इदमेव सूत्रेण उक्तं। सूत्रं च इदम् आद्यसूत्रं साक्षात् ब्रह्मविचारस्य कर्तव्यत्वं प्रतिपादयति, समीचीनं। तावन्मात्रं न, अनुबन्धचतुष्टयं सूचयति इति वक्तव्यम्। अनुबन्धचतुष्टयं विषयः प्रयोजनम् इत्यादिकं। विषयस्तु कः इत्युक्ते ब्रह्मैव, ब्रह्मजिज्ञासा इति ब्रह्मविषयः। संसारनिवृत्तिः अथवा बन्धनिवृत्तिः प्रयोजनं तत् साक्षात् तत्र नोच्यते, अस्माभिः योजनीयं। शारीरकमीमांसाशास्त्रम् इति कृत्वा इति न उपनिषदां यदनुबन्धचतुष्टयं तदेव अस्यापि अनुबन्धचतुष्टयं भवति। उपनिषद्वाक्यानां यत् अनुबन्धचतुष्टयम्, इमानि सूत्राणि तु उपनिषद्वाक्यतात्पर्यनिर्णयार्थं प्रवृत्तानि। यत्र उपनिषद्वाक्यानां तात्पर्ये सन्देहो भवति तत्र सन्देहे सति तन्निर्णयार्थं प्रवृत्तानि सूत्राणि इति कृत्वा उपनिषदां यद् अनुबन्धचतुष्टयं तदेव अत्रापि, उपनिषद्वाक्यानां तदेव अत्रापि अनुबन्धचतुष्टयं। तर्हि मोक्षः प्रयोजनं ब्रह्मविषयः इति वक्तव्यम्। अनेन सूत्रेण साक्षात् यद् उच्यते तदेव इति न, इतोपि अनेके अंशाः सूच्यन्ते। ब्रह्मणः स्वरूपं कीदृशं, जीवब्रह्मणोः ऐक्यं, बन्धस्य मिथ्यात्वम्, एतत् सर्वं अध्यस्तत्वम्, एतत् सर्वं सूत्रेण सूच्यते इति निरूपणीयमस्ति। तत्सर्वम् इदानीं न निरूपयामि, अग्रे सूत्रनिरूपणकाले पश्यामः। एवञ्च एतत् सर्वं तत्र सूत्रेण सूच्यते इति अस्ति, किञ्चित् दर्शयामि। पश्यन्तु, तत्र ब्रह्मविचारः कर्तव्यत्वेन उच्यते, तत्र सन्देहो नास्ति। साक्षादेव जिज्ञासाशब्देन विचारः लक्ष्यते चेत् ब्रह्मविचारः कर्तव्यः। केन कर्तव्यः? नाम जिज्ञासुना इत्येव न, साधनचतुष्टयसम्पन्नेन अधिकारिणा कर्तव्यः। कर्तव्यः इति अध्याह्रियते चेत् किमर्थम् इत्युक्ते बन्धनिवृत्त्यर्थं, मोक्षाय। तर्हि विचारेण बन्धनिवृत्तिर्भवति इति कश्चन कार्यकारणभावः लभ्यते। विचारः कस्य विचारः? ब्रह्मणः विचारः। तर्हि ब्रह्मविषयकज्ञानमेव खलु विचारस्य साक्षात् प्रयोजनं। विचारस्य साक्षात् बन्धनिवृत्तिः प्रयोजनम् इति वक्तुं न शक्यते। तर्हि विचारस्य प्रयोजनं, लोके सिद्धं प्रयोजनं विचार्यविषयकनिर्णयः, अयमेव विचारस्य प्रयोजनं। निर्णयो नाम निर्णयात्मकं ज्ञानं। तर्हि ब्रह्मविषयकविचारेण ब्रह्मविषयकज्ञानं, निर्णयात्मकं ज्ञानं भवति इत्येव वक्तुं शक्यते। परन्तु बन्धनिवृत्त्यर्थम् अयं विचारः कर्तव्यत्वेन उच्यते इत्यस्य अर्थात् किं लभ्यते? यदि अयं बन्धः ज्ञाननिवर्त्यो न स्यात् तर्हि बन्धनिवृत्त्यर्थं विचारस्य उपदेशः असङ्गतः स्यात्। तस्मात् अयं बन्धस्तु ज्ञाननिवर्त्यः इति तु अर्थात् लभ्यते, एवं खलु? बन्धस्तु ज्ञाननिवर्त्यो न स्यात् चेत् बन्धनिवृत्त्यर्थं ज्ञानं न उपयुज्येत, तर्हि विचारस्यापि उपयोगो न स्यात्। तर्हि विचारस्य साक्षात् प्रयोजनं ज्ञानं, ज्ञानस्य तु प्रयोजनं बन्धनिवृत्तिः। ज्ञानं कथं बन्धं निवर्तयति इत्युक्ते तत्रापि योजनीयं। यदि बन्धस्तु अज्ञानकार्यं न स्यात् तर्हि ज्ञानेन न निवर्त्येत। तस्मात् अवश्यं बन्धस्य अज्ञानकार्यत्वं वक्तव्यं, तर्हि मिथ्यात्वम् आगतम्। एवं रूपेण बन्धस्य मिथ्यात्वं सूच्यते, सूत्रेण सूच्यते। इयं सूचनं कथम् इति इयं रीतिः वक्तव्या। अनन्तरं जीवब्रह्म ऐक्यं सूच्यते वा?
तदपि सूच्यते। कथम् इत्युक्ते बन्धस्तु कस्य जीवस्य खलु संसारबन्धः आत्मनि। मम बन्धस्य निवृत्त्यर्थं मया विचारः कर्तव्यः, भवतः बन्धस्य निवृत्त्यर्थं न। मम बन्धः मया आत्मनि अनुभूयमानस्य संसारस्य निवृत्त्यर्थम् इति वक्तव्यम्। मया आत्मनि अनुभूयमानस्य संसारस्य निवृत्त्यर्थं ब्रह्मज्ञानं प्राप्तव्यम् इति प्रतीयते। यतः ब्रह्मविचारः कर्तव्यः, ब्रह्मविचारकरणेन ब्रह्मज्ञानं भवति मम। तर्हि मम यदि ब्रह्मज्ञानं भवति, अनेन ब्रह्मज्ञानेन मम संसारो निवर्तते इति ज्ञायते। कथम् इत्युक्ते ज्ञानम् अज्ञानं निवर्तयति, अज्ञाननिवृत्तिद्वारा संसारनिवृत्तिर्भवति इति पूर्वमेव उक्तम्। ज्ञानं ज्ञानम् अज्ञानं निवर्तयति इत्युक्ते ब्रह्मज्ञानं किम् अज्ञानं निवर्तयति? ब्रह्मविषयकम् अज्ञानं खलु निवर्तयति। ब्रह्मज्ञानं ब्रह्मविषयकम् अज्ञानं निवर्तयति, न तु अन्यविषयकं। तर्हि ब्रह्मविषयक अज्ञानकार्यं बन्धः, ब्रह्मविषयक अज्ञानकार्यं बन्धः यदि न स्यात् तर्हि ब्रह्मज्ञानेन न निवर्तयेत। इयमर्थापत्तिः प्रसिद्धा। तस्मात् तदपि लब्धं, ब्रह्मविषयक अज्ञानकार्यं बन्धः इति। तर्हि ब्रह्मस्वरूपज्ञानं बन्धस्य निवर्तकं। बन्धस्तु कुत्र वर्तते? मयि। तैः मयि विद्यमानस्य बन्धस्य निवृत्त्यर्थं ब्रह्मणः स्वरूपज्ञानं कथम् उपयुज्यते? ब्रह्मणः स्वरूपज्ञानेन ब्रह्मविषयक अज्ञाने निवृत्ते मयि बन्धो निवर्तते इति कथं? मयि प्रतीयमानस्य बन्धस्य निवृत्त्यर्थं अन्यस्य कस्यचित् ज्ञानं कारणम् इति न भवति। तस्मात् ब्रह्म इति यदुच्यते तद् ममैव स्वरूपम् इति यदि न स्यात्, पुनः चिन्तयन्तु तद्विषये। मया तु तस्य प्रारम्भकोटिः उच्यते, तदुपरि चिन्तनीयमस्ति। परन्तु आदौ इदं ज्ञातव्यं, ब्रह्मणः ब्रह्म इति यः पदार्थः सः ममैव स्वरूपम् इति यदि भवति तर्हि ब्रह्मज्ञानं नाम मत्स्वरूपज्ञानमेव भवति। तर्हि मयि इत्युक्ते बन्धस्य निवृत्तिर्नाम एवं कुत्रचित् विद्यमानस्य अन्यत्र निष्कासनमिति न, एवं खलु? एवं नास्ति खलु? तस्मात् मत्स्वरूपविषयक अविद्यैव बन्धस्य कारणं स्यात्, तर्हि मयि विद्यमानो बन्धः निवर्तते इति स्यात्। तर्हि मत्स्वरूपम् एव ब्रह्मशब्देन उच्यते इति अर्थात् लभ्यते। तस्मात् जीवब्रह्म ऐक्यम् अनेन सूच्यते, एतदपि सूच्यते इति लभ्यते। एवञ्च जीवब्रह्म ऐक्यं सूच्यते, बन्धस्य मिथ्यात्वं सूच्यते। बन्धस्य मिथ्यात्वे सूचिते सति किं भवति? बन्धस्य मिथ्यात्वे सूचिते सति ब्रह्मणः अद्वितीयत्वं लभ्यते। तावत्पर्यन्तम् अद्वितीयत्वं न लभ्यते द्वितीयस्य सत्यत्वे। एवञ्च द्वितीयस्य मिथ्यात्वे अद्वितीयत्वं लभ्यते। एवञ्च अद्वितीयं जीवाभिन्नं ब्रह्म अत्र ब्रह्मशब्देन बोध्यते, गृह्यते। अथातो ब्रह्मजिज्ञासा इति सूत्रे। एतावत्तु सूत्रेणैव सूचितम् इति। एतावत् सूचितम् इति तु किञ्चित् अधिकं कल्प्यते इति न मन्तव्यं। वस्तुगत्या अन्यत्र अग्रे बहुषु सूत्रेषु एते अंशाः स्पष्टीक्रियन्ते। तस्मात् अग्रे स्पष्टतया उच्यमान एव अर्थः अत्र सूच्यते, तत्र क्लेशो नास्ति। अत्यन्तम् असम्बद्धं किमपि एवम् अकस्मात् महता यत्नेन सूत्रकारस्य उपरि शिरसि निक्षिप्यते इति तु न। सूत्रकारे एव अग्रे आरम्भणाधिकरणे वा अनेकेषु अधिकरणेषु जगन्मिथ्यात्वम् इत्यादीन् अंशान् निरूपयिष्यति। तस्मात् अग्रे वक्ष्यमाणमेव अंशं प्रथमसूत्रेण सूत्रकारः सूचयति इति कथने किमपि अधिककल्पना अस्माभिः बलात् कल्पना क्रियते इति तु न। एवञ्च एते सर्वे अंशाः सूत्रेण सूच्यन्ते इति जातं खलु। तर्हि
तत्र एकः अंशः ब्रह्मपदार्थः सूत्रेण उच्यमानः ब्रह्मपदार्थः। अततो गत्वा ब्रह्मपदार्थः कः? ब्रह्मपदस्य अनेकत्र रूढिरस्ति। ब्रह्म इति पदमस्ति सूत्रे, ब्रह्मपदस्य अनेकत्र रूढिरस्ति। वेदः, ब्राह्मणजातिः, कमलासनः, हिरण्यगर्भः, एते सर्वे ब्रह्मशब्देन, परमात्मा अपि ब्रह्मशब्देन उच्यते। तर्हि अनेके रूढार्थाः, रूढ्या गृह्यमाणाः अर्थाः अनेके भवन्ति। एवं सत्यपि अत्र तर्हि भवता कः अर्थः गृह्यते इत्युक्ते परमात्मा इति। परमात्मा इत्यपि न, प्रत्यक्चैतन्यं गृह्यते इति वक्तव्यं। प्रत्यक्चैतन्यं, शुद्धं चैतन्यं गृह्यते इति वक्तव्यं। तत्र कथं वक्तव्यम् इत्युक्ते सामान्यतः अस्माभिः इदमेव वक्तुं शक्यते, अग्रे वक्ष्यमाणलक्षणं ब्रह्म इति किम् इति महता आयासेन सन्देहो न कर्तव्यः। यतः वेदः भवति वा कमलासना भवति वा, अग्रे सूत्रं जन्माद्यस्य यतः इति लक्षणं कथयति खलु। तर्हि तेन लक्षणेन यत् लक्षितं उपनिषद्वाक्यानाम् अर्थविचारः एव क्रियते चेत् उपनिषत् प्रसिद्धं यत् उपनिषद्यपि ब्रह्मशब्दः अनेकत्र प्रयुक्तः अस्ति। हिरण्यगर्भोऽपि ब्रह्मशब्देन तत्र उक्तः। तस्मादेतद् ब्रह्म नामरूपम् अन्नञ्च जायते इति दण्डकश्रुतौ ब्रह्मशब्देन जायमानं ब्रह्म उच्यते, कार्यब्रह्म, तदपि ब्रह्मशब्देन उच्यते। भवतु जगत्कारणत्वेन यतो वा इमानि इत्यादि श्रुत्या उच्यमानं ब्रह्म इति तु अग्रिमेण सूत्रेण स्पष्टीभवति। तत्र आशङ्का न कार्या। अस्माभिस्तु यौगिकार्थः स्वीक्रियते इति भाष्यकार्यैरेव प्रदर्शितम्। अयं कश्चन न्यायोपि तत्र ब्रह्मशब्दस्य हि धातुं स्वीकृत्य निरतिशयं बृहत्, निरतिशयः बृहत् ब्रीहि धातोः निष्पन्नं ब्रीहिवृद्धौ तस्मात् धातोः निष्पन्नं रूपं ब्रह्म इति निरतिशयबृहत् इति यौगिकार्थः। रूढार्थानां मध्ये किं ग्राह्यम् इत्यत्र विनिगमनाविरहे योगः समुन्मिषति इति कश्चन न्यायोपि तत्र साम्प्रदायिकैः प्रदर्श्यते। येन केनापि न्यायेन तत्र इदानीं प्रत्यक्चैतन्यं, शुद्धं चैतन्यम् अत्र आत्मस्वरूपभूतं चैतन्यं। शक्त्या बोधो मास्तु, अवयवार्थस्तु सङ्गच्छते खलु, तत्र अवयवार्थस्तु गृह्यते। न पश्यन्तु, शक्त्यां बोध्यते इति मम न आवश्यकं। यौगिकार्थः इत्युक्ते अंशद्वयम् आगतं। योगो नाम अवयवशक्तिः खलु, अवयवद्वयमस्ति तत्र, अवयवः वर्तते। अवयवशक्त्या इत्युक्ते वाक्यतुल्यं जातं तत्। लक्षणया इति बहुतो क्लेशो नास्ति। शुद्धं बोध्यते इति, शुद्धं लक्षणया इत्यपि बहुतो क्लेशो नास्ति। नाम शक्त्या प्रतीयमानम् अर्थं स्वीकृत्य शुद्धस्य उपस्थितिः तत्र सा प्रक्रिया प्रकारान्तरेण द्रष्टव्या। प्रक्रियाविषये किञ्चित् अन्यदेव आलोचनीयं। शक्त्या उच्यते चेदपि ब्रह्मशब्देन परमात्मा बोध्यते, ईश्वरः बोध्यते, तस्य वास्तविकस्वरूपजिज्ञासा क्रियते। ब्रह्मशब्दस्य हि व्युत्पाद्यमानस्य नित्यशुद्धबुद्धं मुक्तत्वादयः अर्थाः प्रतीयन्ते इति भाष्यकारैः उक्तं। तत्र निरूपयिष्यामि, तत्र अग्रे निरूपयिष्यामि, जिज्ञासासूत्राधिकरणे भविष्यति। अस्तु, इदानीं ब्रह्मशब्दः वर्तते, यौगिकार्थः स्वीक्रियते, तावदेव मया इदानीं सद्यः तावदेव उच्यते। किमर्थम् उक्तम् इत्युक्ते, एवञ्च एतस्य ब्रह्मणः विचारः अत्र कर्तव्यः अस्ति। तस्य च अद्वितीयत्वं वक्तव्यं। सूत्रकारेण सूचितमस्ति पूर्वोक्तरीत्या। बन्धस्य मिथ्यात्वं वक्तव्यं,
अज्ञानकार्यत्वेन तदपि सूत्रकारेण सूचितमस्ति। एवञ्च बन्धस्य मिथ्यात्वं सूत्रकारेण सूचितं चेत् तत् समर्थनीयम्। अध्यस्तत्वं विना तत् समर्थयितुं न शक्यते। बन्धस्य मिथ्यात्वं विना ब्रह्मणः सूत्रघटकस्य पदार्थस्य सूत्रघटकब्रह्मपदार्थस्य अद्वितीयत्वं यदि निरूपणीयं तर्हि बन्धस्य मिथ्यात्वम् अवश्यं निरूपणीयं। बन्धस्य मिथ्यात्वं कदा निरूपयितुं शक्यते? अध्यस्तत्वे सति। तर्हि अध्यासो निरूपणीयः। अध्यासस्तु प्रथमतः सम्भावनीयः। तत्र अध्यास एव न सम्भाव्यते आत्मानात्मनोः इति कश्चित् पूर्वपक्षः भवति। न तथा अन्योन्याश्रया इति न। मिथ्यात्वादेव अद्वितीयत्वं सूच्यते सूत्रकारेण। सूत्रकारः किं करोति? बन्धस्य ज्ञाननिवर्त्यत्वं सूचयति। मया कथं क्रमः उक्तः? विचारम् उपदिशति, विचारः कर्तव्यः इति उपदिशति सूत्रकारः। ब्रह्मज्ञानाय विचारः कर्तव्यः। कस्य कृते? साधनचतुष्टयसम्पन्नस्य कृते। साधनचतुष्टयसम्पन्नस्तु स्वकीयं पुरुषार्थं मोक्षमेव पुरुषार्थं पश्यति। मोक्षमेव पुरुषार्थं सः पश्यति। यः मुमुक्षुः स एव साधनचतुष्टयसम्पन्नः। मुमुक्षापि तत्र साधनचतुष्टये अन्तर्भूता। तर्हि मोक्षाय विचारः इति वक्तव्यं। मोक्षाय विचारः इत्युक्ते बन्धनिवृत्त्यर्थमिति। बन्धनिवृत्त्यर्थं किं साधनं दर्शयति? विचारं साधनं दर्शयति। विचारस्तु ज्ञानद्वारा। ज्ञानं यदि बन्धं निवर्तयति इत्युक्ते अविद्यानिवृत्तिद्वारा इति। तर्हि अविद्याकार्यत्वं बन्धस्य आगतम्। अविद्याकार्यत्वेन मिथ्यात्वं सूचितं। मिथ्यात्वं यदि भवति तर्हि अवश्यम् अद्वितीयत्वम् आयाति, तावदेव। मिथ्यात्वं सूचयन् सूत्रकारः ब्रह्मणः अद्वितीयत्वं सूचयति इति वक्तव्यं। तर्हि मिथ्यात्वं सूत्रकारः सूचयति इति वक्तव्यं चेत् मिथ्यात्वं कथं सूचयति? अध्यस्तत्वात् इति वक्तव्यम्। अध्यासश्च कयोः? आत्मानात्मनोः इति वक्तव्यम्। आत्मानात्मनोः इति कथम् इत्युक्ते आत्मैव ब्रह्म इति सूचितं। तदपि मया उक्तम्। आत्मैव ब्रह्म ऐक्यं सूचितं सूत्रकारेण। यदि ऐक्यमपि सूचितं तर्हि आत्मा अनात्मनोः बन्धः, आत्मा अनात्मनोः परस्पराध्यासो वक्तव्यः। आत्मनि अनात्मा अध्यस्तः, एवं खलु? आत्मनि अनात्मा अध्यस्तः इति निरूपणीयम्। अयं निरूपणक्रमः सम्यक् बुद्धौ स्थापनीयः। आत्मनि अनात्मा अध्यस्तः, एवञ्च आत्मानात्मनोः परस्पराध्यासो भवति इति निरूपणीयम्। तर्हि एवम् आत्मानात्मनोः परस्पराध्यासे सिद्धे अनात्मनः मिथ्यात्वं सिद्ध्यति। अनात्मनः मिथ्यात्वे सिद्धे एव ज्ञाननिवर्त्यत्वम् उपपादयितुं शक्यते। ज्ञाननिवर्त्यत्वम् उपपादयितुं शक्यते। ज्ञाननिवर्त्यत्वम् उपपादयितुं शक्यते चेदेव ज्ञानस्य विचारसाध्यत्वं सार्थकं भवति। विचारसाध्यत्वं ज्ञानस्य उक्त्वा प्रयोजनम् अन्यथा न भवति। तदा एव सूत्रकारेण विधीयमानः ब्रह्मविचारः मुमुक्षोः कृते उपयुज्यते। अन्यथा मुमुक्षोः कृते सः विचारः नैव उपयुज्येत। अनया रीत्या विचार्यमाणे किं भवति? आत्मानात्मनोः अध्यासः उपपादनीयः। तत्र पूर्वपक्षी पृच्छति आत्मानात्मनोः अध्यास एव उपपादयितुं न शक्यते इति। तस्य प्रथमतः एव खण्डनं कृत्वा एव अग्रे निरूपणं सम्भवति इति कृत्वा भाष्यकारः आत्मानात्मनोः अध्यासं समर्थयितुम् अध्यासभाष्यं रचयति इति। एवञ्च एतस्य अध्यासभाष्यस्य रचनेन किं भवति इत्युक्ते अध्यासस्य उपपादनेन विषयप्रयोजनयोः सिद्धिर्भवति। विषयप्रयोजनयोः सिद्धिर्भवति। विषयप्रयोजनयोः सिद्धिं विना अनुबन्धचतुष्टयं न सिद्ध्यति। तर्हि विचारस्य आरम्भ एव
न उपपादयितुं शक्यते इति। तथा च अन्ततो गत्वा अधिकरणरचना यदा कर्तव्या, जिज्ञासाधिकरणं यदा अस्माभिः रचनीयं, जिज्ञासाधिकरणम् आरचयत इति प्रश्नः भवति खलु। कथं रचनीयमस्ति? विषयवाक्यं, विषयः, सन्देहः, एवं रीत्या वक्तव्यम्। अधिकरणस्य पञ्चाङ्गानि वक्तव्यानि, विषयो विषयश्चैव, पूर्वपक्षः, तदुत्तरं सङ्गतिश्च इति एवं रूपेण वक्तव्यं। तर्हि अत्र जिज्ञासासूत्रम् अथातो ब्रह्मजिज्ञासा इति सूत्रं किं परम् इत्युक्ते विचारकर्तव्यता परं, ब्रह्मविचारकर्तव्यतां बोधयति। तर्हि विचारकर्तव्यता इत्युक्ते शास्त्रम् आरम्भणीयम् इति बोधयति इत्यर्थः। ब्रह्मविचारात्मकं शास्त्रम् आरम्भणीयम् इति। तर्हि अस्य सूत्रस्य मूलभूतं किञ्चित् श्रुतिवाक्यं भवति। आत्मा वा अरे द्रष्टव्यः श्रोतव्यो मन्तव्यो निदिध्यास्तव्यः। तत्रैव आत्मविचारः कर्तव्यः तत्रैव उच्यते। सः विचारः विधीयते इति केचन वदन्ति, न विधीयते। कथञ्चित् भवतु, तत्र विचारे तात्पर्यमस्ति सूत्रस्य, श्रुतेः। एवञ्च इदमेव अत्र विषयवाक्यम् इति चिन्तयामः। आत्मा वा अरे द्रष्टव्यः श्रोतव्यः इति विषयः, विषयवाक्यम्। अस्मिन् विषयवाक्ये सन्देहः, सिद्धान्तस्य विपरीतः खलु पूर्वपक्षः। पूर्वपक्षं सिद्धान्तं च घटयित्वा सन्देहो वक्तव्यः। इदं श्रुतिवाक्यं ब्रह्मविचारस्य कर्तव्यत्वं बोधयति वा न वा? यदि ब्रह्मविचारस्य कर्तव्यत्वं बोधयति तर्हि ब्रह्मविचारात्मकं शास्त्रम् आरम्भणीयं भवति, नो चेत् नैव आरम्भणीयं। तर्हि इदं वाक्यं ब्रह्मविचारस्य कर्तव्यत्वं बोधयति। किमर्थं बोधयति? मुमुक्षोः ब्रह्मविचारस्य फलं मोक्षाय उपयुज्यते। मोक्षाय ब्रह्मविचार एव कर्तव्यः तत्त्वज्ञानद्वारा इति। तर्हि अस्य विपरीतपक्षः कः भवति? विचारः न कर्तव्यः इति। तथा च पूर्वपक्षसमर्थनं कर्तव्यं। पूर्वपक्षी किं वदेत्? विचारो न कर्तव्यः, ब्रह्मविचारस्य आरम्भणीयत्वम् अत्र नैव उपपादयितुं शक्यते। कुतः? कुतः इत्युक्ते ब्रह्मविचारस्तु कदा सार्थको भवति? यदि ब्रह्मज्ञानं बन्धं निवर्तयेत्। ब्रह्मज्ञानं विचारेण जायमानं ज्ञानं यदि बन्धं निवर्तयेत् तर्हि ब्रह्मविचारः सार्थको भवति। विचारेण जायमानं ज्ञानं बन्धं नैव निवर्तयिष्यति। कुतो न निवर्तयिष्यति? बन्धस्य सत्यत्वात्। कुतः बन्धः सत्यः? आत्मानात्मनोः परस्पराध्यासस्य निरूपयितुम् अशक्यत्वात्। जातं वा? किमर्थं निरूपयितुं न शक्यते? तदुच्यते। एवं रूपेण तर्हि भाष्यकारः किं करोति? असङ्गतं किमपि लिखति इति न। शास्त्रस्य अनारम्भणीयत्वे पूर्वपक्षीकर्तव्ये पूर्वपक्षिणां युक्तिम् आदाय पूर्वपक्षं व्यवस्थाप्य आत्मानात्मनोर अध्यासो निरूपयितुं शक्यते इति सिद्धान्तं प्रदर्श्य जिज्ञासाधिकरणस्य यः निर्णयः तदा अपेक्षितमेव, इत्युक्ते विषयप्रयोजनयोः सम्पादनाय इत्येव। अन्ततो गत्वा शास्त्रस्य विषयः सिद्ध्यति चेत् प्रयोजनं सिद्ध्यति। यदि विषयः एव न भवति तर्हि प्रयोजनमपि न स्यात्। विषयः यदि सिद्ध्यति तर्हि प्रयोजनं सिद्ध्यति। विषयस्तु कः इत्युक्ते अद्वितीयं ब्रह्म। अद्वितीयं नाम जीवाभिन्नं ब्रह्म विषयः। जीवाभिन्नं ब्रह्म विषयः इति निरूपणीयं चेत् बन्धस्य मिथ्यात्वं वक्तव्यम्, अनात्मनः मिथ्यात्वं वक्तव्यम्। अन्यथा जीवब्रह्म ऐक्यम् इत्येतत् दुर्निरूपम्। तस्मात् जीवब्रह्म ऐक्यं निरूपणीयं चेत् अनात्मनः मिथ्यात्वम् अवश्यं वक्तव्यम् इति। तन्मिथ्यात्वनिरूपणाय अध्यासो वक्तव्यः। तदर्थम् अध्यासभाष्यं रचयति। तेन अनात्मनः आत्मनि अध्यासे सिद्धे मिथ्यात्वं सम्भाव्यते। तेन च शास्त्रस्य विषयसिद्ध्या शास्त्रम् आरम्भणीयम् इति जिज्ञासाधिकरणस्य निरूपणम् अग्रे कर्तुं शक्यते इति उपोद्घातसङ्गत्या इदं रचयति। एवं
तद्वक्तुं सम्प्रदायः ज्ञातव्यः एवमेव अन्यथा केवलं पङ्क्तियोजनेन प्रयोजनं नास्ति इदानीं पङ्क्तियोजनं कर्तव्यं समयः अस्ति वा किञ्चित् पूर्वपक्षपङ्क्तिं योजयित्वा समापयामः तत्र क्लेशो नास्ति पङ्क्तियोजने क्लेशो नास्ति युष्मदस्मत्प्रत्ययगोचरयोः विषयविषयिणोस्तमप्रकाशवद्विरुद्धस्वभावयोरितरेतरभावानुपपत्तौ सिद्धायां तद्धर्माणामपि सुतराम् इतरेतरभावानुपपत्तिः इत्यतः अस्मत्प्रत्ययगोचरे विषयिणि चिदात्मके युष्मत्प्रत्ययगोचरस्य विषयस्य तद्धर्माणाञ्च अध्यासः एवं तद्विपर्ययेण विषयिणस्तद्धर्माणाञ्च विषये अध्यासः मिथ्येति भवितुं युक्तम् इति पर्यन्तं पूर्वपक्षः अत्र किञ्चित् वक्तव्यम् अध्यासो मिथ्येति भवितुं युक्तम् इति पूर्वपक्षः इति उच्यते अध्यासः मिथ्या इति सिद्धान्तः खलु अध्यासो मिथ्या इति अस्माकं सिद्धान्तः खलु अयं कथं पूर्वपक्षः इत्युक्ते तथा न अत्र मिथ्या इति शब्दस्य अस्माकम् इदानीं यः प्रसिद्धः अर्थः सः न मिथ्याशब्दः द्व्यर्थः अनिर्वचनीयतावचनः अपन्नववचनश्चेति इति भामति मिथ्या इत्युक्ते मिथ्या भवति इत्युक्ते नास्ति इत्यर्थः नाम न तथा न अपन्नववचनः अत्र सरलतया उच्यते चेत् अत्र भाष्यकारैः अध्यासो मिथ्येति भवितुं युक्तम् इति केनाभिप्रायेण लिख्यते इति चेत् अध्यासो न सम्भवति नैव निरूपयितुं शक्यते इत्यर्थः तर्हि पूर्वपक्षः अध्यासो मिथ्या इति अस्माभिः अन्यस्मिन् अर्थे उच्यते अध्यासः मिथ्या इत्युक्ते ज्ञाननिवर्त्यः तदन्यत् अयमर्थः न विवक्षितः अपन्नवो नाम निषेधः क्रियते आत्मानात्मनोरध्यासः भवितुमर्हति वा न वा इति पृष्टे अस्माभिः किं वक्तव्यं भवितुमर्हति इति खलु वक्तव्यं न भवितुमर्हति इति पूर्वपक्षिणा उच्यते आत्मानात्मनोरध्यासः नैव भवितुमर्हति इत्यर्थे अध्यासो मिथ्येति भवितुं युक्तम् इदमेव अपन्नववचनः इत्युक्ते अपन्नवो नाम निषेधः अथवा निन्दा निषेधः मिथ्यात्वशब्दस्य अपन्नववचनत्वं स्वीकृत्य एव मिथ्याशब्दस्य मिथ्यात्वम् इत्यादिकम् आरोपः तथा अत्र मिथ्यात्वं मिथ्या इत्युक्ते अनिर्वचनीयतावचन एव न द्वितीयमिथ्यात्वशब्दस्य तस्यापि मिथ्यात्वं इत्येव अपन्नववचनो न अत्र भाष्ये मिथ्येति भवितुं युक्तम् इति अयं सिद्धान्तो न किमर्थम् आत्मानात्मनोः इतरेतर अध्यासः परस्पर अध्यासः नैव भवितुमर्हति इति चेत् न इति खण्डनं कर्तव्यं भवितुमर्हति इति सिद्धान्तः एवञ्च इदानीं किमर्थम् आत्मानात्मनोरध्यासः न भवितुमर्हति इत्यत्र युक्तिरुच्यते नाम का युक्तिर्वक्तव्या अध्यासस्य सामग्री नास्ति अध्यासस्य या प्रसिद्धा सामग्री सा अत्र निरूपयितुं न शक्यते इत्येव अध्यासस्य सामग्री निरूपयितुं न शक्यते चेत् अध्यासो न भवति तस्मात् अध्यासो मिथ्येति भवितुं युक्तम् इति पर्यन्तं पूर्वपक्षग्रन्थः तथापि इत्यारभ्य सिद्धान्तग्रन्थः तथापि इत्यारभ्य सिद्धान्तग्रन्थेन अध्यासस्य सामग्री निरूपयितुं शक्यते तस्मात् अध्यासो भवति इत्येव वक्ष्यते अध्यासस्य सामग्री निरूपयितुं न शक्यते इति पूर्वपक्षिणां वदतः पूर्वपक्षिणः कः आशयः इति आरम्भे युष्मदस्मत्प्रत्ययगोचरयोः विषयविषयिणोः तमप्रकाशवद्विरुद्धस्वभावयोः इति तमः प्रकाशवत् अन्धकारः प्रकाशयोरिव अन्धकारस्य प्रकाशस्य च यथा अत्यन्तविरुद्धस्वभावत्वात् अन्धकारे प्रकाशतादात्म्यारोपः प्रकाशे अन्धकारतादात्म्यारोपश्च भवति वा अन्धकारं दृष्ट्वा प्रकाशः इति भ्रमः प्रकाशं दृष्ट्वा अन्धकारः इति भ्रमो वा कस्यापि न भवति इतिवत् आत्मनि अनात्माध्यासो न भवति निरूपयितुं न शक्यते
आत्मा स्वप्रकाशः, अनात्मा जडः। एवञ्च चित् जडयोः अत्यन्तविरुद्धस्वभावयोः परस्पराध्यासो न भवति। सम्यक्, अयमेव पूर्वपक्षिणाम् आशयः। तत्र विशेषणं युष्मदस्मत्प्रत्ययगोचरयोः विषयविषयिणोः कस्य विशेषणम्? आत्मा अनात्मनोः इति। युष्मदस्मत्प्रत्ययगोचरयोर्विषयविषयिणोस्तमत्प्रकाशवद् विरुद्धस्वभावत्वात् विषयविषयिणोः आत्मा अनात्मनोः। आत्मा विषयी, अनात्मा विषयः। आत्मा विषयी इति कुतः उच्यते? ज्ञानस्वरूपत्वात्। ज्ञानं खलु विषयी, विषयः अस्य अस्ति इति विषयी, तावदेव। विषयप्रकाशकं ज्ञानं, ज्ञानस्वरूपः आत्मा इति कृत्वा आत्मा विषयी इति वक्तुं शक्यते। अन्यत् सर्वं विषयः। शरीरमारभ्य घटपटादि प्रपञ्चं सर्वोपि विषयः, दृश्यः। इदं तु दृग्दृश्ययोः इत्यर्थः, तावदेव। विषयविषयिणोः आत्मानात्मनोः युष्मदस्मत्प्रत्ययगोचरयोः इत्यस्ति। आत्मा अस्मत्प्रत्ययगोचरः, अनात्मा युष्मत्प्रत्ययगोचरः इति। अत्र एका शङ्का भवति, आत्मा अस्मत्प्रत्ययगोचरः इति भवतु, अनात्मा युष्मत्प्रत्ययगोचरः भवति वा? नास्ति। इदम् इति खलु अनात्मा निर्दिश्यते। इदमर्थः, इदम् इति अनात्मा निर्दिश्यते। तर्हि इदं प्रत्ययगोचरः इति वक्तव्यमासीत्। त्वम् इति अनात्मा सामान्यतः न निर्दिश्यते इति। तर्हि किमर्थम् एवं भाष्यकारैः लिख्यते इति शङ्कां कृत्वा एवं समाधानं दत्तं। एकदेशः त्वम्पदेन निर्दिश्यते, एकदेशः। तथापि सामान्यतः इदम् इति खलु जडस्य निर्देशः क्रियते। तर्हि किमर्थं भाष्यकारैः युष्मत् शब्दः किमर्थं प्रयुक्तः इति शङ्काम् उद्भाव्य भामत्यादिषु परिहारः उक्तः। सत्यम्, इदमस्मत्प्रत्ययगोचरयोः इति लेखनीयमासीत्। इदमस्मत्प्रत्ययगोचरयोः इति लेखनीये युष्मत्पदग्रहणम् अत्यन्तविरोधस्फोरणार्थम् इत्युक्तं। तथा हि इदं पदार्थस्य अहं पदार्थस्य इदं पदस्य अहं पदस्य समानाधिकरण्येन निर्देशः लोके भवति। अयमहमस्मि, अयमहम्, इमे वयम्, अयम् अहम्, इमे वयम् इत्येवं समानाधिकरण्येन निर्देशः लोके दृश्यते। तस्मात् अत्यन्तविरोधस्तु इदं पदार्थेन निर्दिश्यमानस्य अहं पदार्थेन निर्दिश्यमानस्य च तथा विरोधप्रतीतिर् न भवति। परन्तु कदापि त्वमहम् इति न भवति। त्वमहम् इति भवति वा? यूयं वयम् इति समानाधिकरण्येन प्रयोगस्तु सर्वथा लोके न भवति इति कृत्वा तदर्थयोः अत्यन्तविरोधस्फोरणं कर्तव्यमस्ति। इदानीं पूर्वपक्ष उपपादनाय इदमस्मत्प्रत्ययगोचरयोः इत्युक्ते तयोर्विषययोः विरोधस्फोरणं कर्तव्यं। तदर्थम् इदमस्मत्प्रत्ययगोचरयोः इत्येव वक्तव्यमासीत्, परन्तु तत् त्यक्त्वा युष्मदस्मत्प्रत्ययगोचरयोः इति लिख्यते इति। तत्र लक्षणया अर्थः गृह्यतां, चिन्ता नास्ति। परन्तु निर्देशस्तु सूचनाय, विरोधसूचनाय एवं निर्देशः क्रियते। सर्वत्र युष्मत्पदप्रयोगः अनात्मसु नास्ति चेत् मास्तु, लक्षणया एव अत्र अर्थो गृह्यतां। भाष्यस्थपदे साक्षिभास्यम् अत्र युष्मत्प्रत्ययगोचरः इति शब्देन साक्षिभास्यं निर्दिश्यते लक्षणया। अस्मत्प्रत्ययगोचरः इति शब्देन साक्षी निर्दिश्यते। साक्षीभूतः आत्मा लक्षणया निर्दिश्यते। लक्षणया एव अर्थो गृह्यतां भाष्यवाक्ये। किमर्थं भाष्यकारैः लाक्षणिकशब्दप्रयोगः कृतः इत्यस्य उत्तरं विरोधस्फोरणाय जातं। विरोधस्फोरणाय एवं शब्दप्रयोगस्तु क्रियते। लक्षणया अर्थः ग्राह्यः अस्माभिः। लक्षणया कः अर्थो ग्राह्यः? साक्ष्यं नाम साक्षिभास्यं।
एवञ्च साक्षिभास्यं यत्किञ्चिदस्ति शरीरम् इन्द्रियम् आरभ्य बाह्यघटपटादिपर्यन्तं सर्वं दृश्यं यदस्ति सर्वं साक्षिभास्यं युष्मत्प्रत्ययगोचरः इति शब्देन लक्षणया उच्यते। एवञ्च साक्षिभास्यस्य सर्वस्यापि अत्र साक्षिणी अध्यासः दृश्यस्य सर्वस्यापि दृशि अध्यासः अयमेव आत्मानात्मनोरध्यासः इत्यनेन वक्तव्यमस्ति। तर्हि युष्मदस्मत्प्रत्ययगोचरयोर्विषयविषयिणोः तमः प्रकाशवद्विरुद्धस्वभावयोः इतरेतरभावानुपपत्तौ इतरेतरभावः नैव भवितुमर्हति इत्यस्यां स्थितौ इतरेतरभावो नाम तादात्म्यं नैव भवितुमर्हति इति तु स्थितिः न भवति किल। अत्र विरोधो नाम विरोधशब्देन विरोधः अनेकविधः उच्यते। तर्कशास्त्रेपि वध्यघातकभावः असामानाधिकरण्यम् एतत् सर्वं तर्कशास्त्रेपि उच्यते। परस्पर अतादात्म्यरूपः विरोधः अत्र विवक्षितः न तु असामानाधिकरण्यरूपः विरोधः इत्यपि व्याख्यानेषु स्पष्टीक्रियते। किमर्थम् इत्युक्ते तमः प्रकाशवत् इत्युक्तं। तमः प्रकाशयोः अत्रैव तमसः भावरूपत्वं निरूप्यते। एवम् अत्रैव पञ्चपादिकादिषु विवरणादिषु तमसः भावरूपत्वविचारः अत्रैव भवति। तमप्रकाशयोः सामानाधिकरण्यं भवति किल भवति। अस्मिन्नेव प्रकोष्ठे तस्मिन् प्रदेशे ईषद् अन्धकारोऽपि अस्ति ईषद् प्रकाशोऽपि अस्ति। अत्र अन्धकारः अस्ति वा अस्ति अवच्छेदकभेदेन एकावच्छेदेनैव अस्ति भोः। अवच्छेदकभेदेन न एकावच्छेदेनैव ईषद् अन्धकारः अस्ति ईषद् प्रकाशोऽपि अस्ति। प्रकाश एव नास्ति तर्हि किमपि न दृश्येत अन्धकारोऽपि अस्ति इति प्रतीत्या एतत् कदा इत्युक्ते तमसः भावरूपत्वे निर्णीते। तमसः भावरूपत्वे निर्णीते। भावरूपस्य तमसः उच्चावचभावः सम्भाव्यते। ईषत्तमः गाढं तमः सर्वं भवति किल। इति वदेव तमसः भावरूपत्वे निर्णीयमाने स्वल्पं तमः अधिकं तमः इति उच्चावचभावः सम्भाव्यते। एवञ्च ईषत्प्रकाशेन सह ईषत्तमः सामानाधिकरण्येन भवितुमर्हति इति कृत्वा तमप्रकाशयोर्यो विरोधः स एव अत्र विरोधशब्देन वक्तव्यः इति भवति। तमप्रकाशयोः तर्हि कः विरोधः इत्युक्ते अन्यस्य अन्यतादात्म्यं न भवति इति। अस्य अर्थः कः। तमः कदापि प्रकाशो न भवति प्रकाशस्तु कदापि तमः न भवति। प्रकाशः तमः भवति वा न भवति। तद्वत् आत्मा अनात्मा नैव भवति। आत्मा अनात्मापि न भवति। एवञ्च आत्मानात्मनोः आत्मा अनात्मा न भवति अनात्मा आत्मा अपि न भवति। सामानाधिकरण्यं भवेत् एवं किल। असामानाधिकरण्यरूप एव विरोधः अत्र उच्यते इत्युक्ते अयुक्तं तत्। सामानाधिकरण्यं भवति किल। सामानाधिकरण्यम् इष्यते। आत्मानात्मनोः सामानाधिकरण्यं न भवति वा न्यायादिशास्त्रेषु दृश्यताम्। आत्मानात्मनोः सामानाधिकरणम् इष्यते। आत्माधिकरणम् इति यद्यपि न भवति तेषां भवतु अधिकरणमिति विवक्षा मास्तु। आत्मवति आत्मसम्बद्धे प्रदेशे अनात्मसम्बन्धो भवति वा न वा भवति। तर्हि असामानाधिकरण्यरूपः विरोधः आत्मानात्मनोर्वक्तुं न शक्यते। तस्मात् अतादात्म्यरूपः विरोधः अत्र विवक्षितः इति ज्ञातव्यम्। एवञ्च एतादृशविरोधः अत्र एवम् अनयोः सत्यं वास्तविकं तादात्म्यम्। अत्र अस्माभिः प्रष्टुं शक्यते वास्तविकतादात्म्यस्य का अपेक्षा इत्युक्ते अस्ति अपेक्षा। अत्र पूर्वपक्षिणा किं वक्तव्यम् अध्यासस्य सामग्री नास्ति इति किल वक्तव्यं। तर्हि
अधिष्ठान आरोप्ययोः वास्तविकं तादात्म्यम् अध्यासस्य कृते अपेक्षते वा इति चिन्तनीयम्। इत्युक्ते अपेक्षते इति वदति पूर्वपक्षी। अपेक्षते इदानीम् आत्मनि अनात्माध्यासो वक्तव्यः इति खलु स्थितिः। तर्हि आत्मा अधिष्ठानम्, अनात्मा आरोप्यः। अनयोः तादात्म्यं न भवति, तस्मात् अध्यासो न भवति इति इदानीम् उक्तं स्यात्। भोः अनयोः वास्तविकतादात्म्यस्य का अपेक्षा अध्यासस्य कृते इति चेत् सः वदति अस्ति अपेक्षा। अधिष्ठान आरोप्ययोः वास्तविकं तादात्म्यम् अपेक्षते। कथम् इति चेत् अपेक्षते शुक्तौ इदं रजतम् इति भ्रमः। अत्र शुक्तिरूपयोः तादात्म्यम् इत्यस्य अर्थः कः? अपेक्षते इत्युक्ते शुक्तिः इदम् इति प्रकाशते। इदं पदार्थः अधिष्ठानम्। इदं पदार्थस्य रजतेन सह तादात्म्यं, वास्तविकं तादात्म्यं क्वचित् अपेक्षते। आपणे इदं रजतम् इति इदं पदार्थे नाम एवं विवक्षा वर्तते, केनचित् रूपेण वा शुक्तित्वेन तादात्म्यं मास्तु, इदं त्वेन रूपेण केनचित् रूपेण अधिष्ठानस्य आरोप्येण सह तादात्म्यं वास्तविकम् अपेक्षते। सूक्ष्मः विषयः। एवमेव उक्त्वा यदा सिद्धान्तः कथम् आरभ्यते तदा ज्ञातव्यं। तदा एव सिद्धान्ते यः अंशः खण्डिते तदनुसारेण पूर्वपक्षः सम्यक् योजनीयः। यत्किमपि आपादतः कथनेन प्रयोजनं नास्ति। सम्प्रदायः वर्तते अस्य भाष्यस्य व्याख्यानस्य, सः सम्प्रदायः तथा अनुसरणीयः। केनचित् रूपेण अधिष्ठानस्य आरोप्येण सह वास्तविकं तादात्म्यम् अपेक्षते इति पूर्वपक्षिणः आशयः। तदस्ति। आपणे इदं रजतम् इति इदं पदार्थस्य रजतेन सह वास्तविकं तादात्म्यम् अस्ति। इदं रजतमेव खलु आपणे, इदम् इति प्रतीयमानं रजतमेव, तर्हि वास्तविकं तादात्म्यमस्ति। तदपि किमर्थं भोः इति पृष्टे पूर्वपक्षिणः आशयः प्रमाजन्यसंस्कार एव भ्रमहेतुः। नैयायिकैः एवमेव उच्यते। भ्रमं प्रति संस्कारः हेतुः। तत्र पूर्वपक्षिणां मतं प्रमाजन्यसंस्कार एव भ्रमस्य हेतुः इति। तदेव अस्माभिः खण्ड्यते। एवं नापेक्षते। ज्ञानसंस्कारः अध्यासः हेतुः इत्येव, प्रमाजन्यसंस्कारः इति नापेक्षते इति। इदानीं गतिः अवगता खलु। इदमेव सिद्धान्तिना खण्डनीयमस्ति। तर्हि पूर्वपक्षिणां मतं किम् इत्युक्ते प्रमाजन्यसंस्कारः परमात्मकानुभवजन्यसंस्कारः। परमात्मकानुभवजन्यसंस्कारं विना अध्यासो न भवति, भ्रमो न भवति। तर्हि आपणे इदं रजतम् इति परमात्मक अनुभवः अस्ति, तज्जन्यसंस्कारः वर्तते। तस्मात् अन्यत्र शुक्त्यादौ इदं रजतम् इति भ्रमः भवति। प्रकृते तु आत्मानात्मनोः आत्मनि कुत्रचित् प्रमा अस्ति इत्युक्ते आत्मनः अनात्मनश्च किं केनचित् रूपेण तादात्म्यं वास्तविकं निरूपणीयं भवति। यदि प्रमा अपेक्षते तर्हि प्रमायाः विषयः वास्तविकः भवति खलु। अतर्थं वास्तविकं तादात्म्यम् अपेक्षते इति मन्यते। प्रमा निरूपणीया चेत् प्रमायाः विषयः वास्तविकः इति कृत्वा अत्रापि आत्मनः अनात्मनश्च तादात्म्यावगाहिनी प्रमा अपेक्षते। तर्हि प्रमायाः विषयस्य वास्तविकत्वम् अपेक्षते इति कृत्वा आत्मानात्मनोस्तादात्म्यमपि वास्तविकम् अपेक्षते। तत्त्वया निरूपयितुं न शक्यते। तस्मात् आत्मात्मनोः अध्यासो न भवति। अयमर्थः। प्रमाजन्यसंस्कारस्य अभावात् अध्यासो न भवति इत्येव खण्डयितुं क्लेशः नास्ति। परन्तु किम् उच्यते इति सम्यक् अवगन्तव्यम्। तमप्रकाशवद्विरुद्धस्वभावयोः इतरेतरभावानुपपत्तौ वास्तविकतादात्म्यस्य निरूपयितुम् अशक्यत्वात्। जातं वा?
अनुपपत्तौ सिद्धायां तत् धर्माणामपि सुतराम् इतरेतरभावानुपपत्तिः। यदि धर्मिणोः तादात्म्यं निरूपयितुं न शक्यते तर्हि धर्माणामपि विनिमयो भवता सम्यक् उक्तं, विनिमयः निरूपयितुं न शक्यते इति। अत्र धर्मिणोः इतरेतरभावः, धर्माणाम् इतरेतरभावः इति शब्दद्वयमस्ति। धर्मिणोः इतरेतरभावो नाम पूर्वोक्तरीत्या तादात्म्यं, धर्माणाम् इतरेतरभावो नाम तादात्म्यं न, परस्परविनिमयः। इत्युक्ते अयोदहति इत्यध्यासः। अयोदहति इत्यत्र अयसि विद्यमानं काठिन्यं तत्र अग्नौ प्रतीयते, अग्नौ विद्यमानम् औष्ण्यम् अयः पिण्डे प्रतीयते, एवं खलु। अग्नेः धर्मः औष्ण्यम् अयः पिण्डे, अयसः काठिन्यम् अग्नौ। कठिनोऽयम् अग्निः, कठिनोऽयं दहति इति। अयं नाम अस्ति अस्ति कठिनः अयं दहति, कठिनः अग्निः इत्येव प्रतीतिर्न स्यात्, परन्तु अयं कठिनपदार्थः अयं मां दहति इति अस्ति इति प्रतीतिरस्ति खलु। मां दहति कः? अयमेव, अयम् अयः पिण्डः। कठिनपदार्थः मां दहति, काठिन्यं कुत्र अस्ति? दहन् पदार्थः कः? अग्निः। किं जातम्? अग्नेर्धर्मः अयसि प्रतीयते, अयसः धर्मः अग्नौ प्रसिद्धम्। एवञ्च धर्माणाम् अयं विनिमयो नाम अन्यधर्मस्य अन्यत्र प्रतीतिः, अन्यधर्मस्य अन्यत्र प्रतीतिः विनिमयः। अयमेव धर्माणां परस्पराध्यासो नाम कः? तादात्म्यं न, अन्यधर्मस्य अन्यत्र प्रतीतिः। एवञ्च धर्माणां परस्पराध्यासाय धर्मिणोस्तादात्म्याध्यासः अपेक्षते इति कश्चन न्यायः। यत्र धर्माणां परस्पराध्यासः तत्र धर्मिणोस्तादात्म्याध्यासः इत्यस्ति। प्रकृते आत्मधर्मस्य चैतन्यस्य अनात्मनि शरीरे प्रतीतिरपेक्षते। आत्मधर्मस्य चैतन्यस्य शरीरे चेतनमिदं शरीरम् इति प्रतीत्यर्थं आत्मधर्मस्य चैतन्यस्य जडे शरीरे प्रतीतिरपेक्षते। शरीरधर्मस्य स्थूलत्वादेः आत्मनि प्रतीतिरपेक्षते। अहं स्थूलः इत्यादि भ्रमनिर्वाहाय। सर्वोप्ययं भ्रमः बन्धः, बन्धशब्देन उच्यते। तथा च यत्र धर्मिणोस्तादात्म्यं निरूपयितुं न शक्यते तत्र धर्मिणोरध्यासो न भवति। धर्मिणोः परस्पराध्यासाभावे तद्धर्माणामपि परस्पराध्यासो न भवति। अयं प्रसिद्धो विषयः। तदेव उच्यते तद्धर्माणामपि सुतराम् इतरेतरभावानुपपत्तिः इत्यतः किं भवति? अस्मत्प्रत्ययगोचरे विषयिणि चिदात्मके। अस्मत्प्रत्ययगोचरः विषयी, सः कः? चिदात्मा, चिद्रूपः आत्मा। तस्मिन् चिदात्मके आत्मनि युष्मत्प्रत्ययगोचरस्य विषयस्य तद्धर्माणां च अध्यासः। विषयस्य अध्यासः तद्धर्माणां च। विषयः शरीरम् इति स्वीक्रियतां, शरीरादिकं। शरीरादीनाम् आत्मनि तादात्म्याध्यासोऽपि निरूपयितुं न शक्यते। तद्धर्माणां स्थौल्यादीनाम् अध्यासोऽपि निरूपयितुं न शक्यते। एवं तद्विपर्ययेण विषयिणः तद्धर्माणां च विषये अध्यासः सोऽपि निरूपयितुं न शक्यते। परस्पराध्यासः आवश्यकः। अध्यासस्थले सर्वत्र परस्परमेव अस्य धर्मः तत्र प्रतीयते, तस्य धर्मः अत्र प्रतीयते। विषयिणः धर्माः विषये प्रतीयन्ते, विषयस्य धर्माः विषयिणि प्रतीयन्ते। संसर्गाध्यासः इत्यर्थः। विषयिणः चिदात्मनः विषये अनात्मनि अध्यासो नाम स्वरूपेण अध्यासो न, तस्य संसर्गाध्यासः। यतः विषये आत्मनः अनात्मनि अध्यासः इत्युक्ते स्वरूपेण अध्यासश्चेत् तत् मिथ्यात्वं स्यात्, स्वरूपेणैव मिथ्यात्वं स्यात्। अतः संसर्गाध्यासः, संसर्गमात्रम् अध्यस्यते इत्येव। तत् प्रक्रिया निरूपणदशायां ग्रन्थेषु अधीतमस्माभिः। तदेव तदुभयमपि निरूपयितुं न शक्यते। यद्यपि परस्पराध्यासस्थले आत्मनः शरीरे अध्यासः, शरीरस्य आत्मनि अध्यासः इति एवम् अस्माभिः कथ्यते, तावता अधिष्ठानद्वयम् इति न। अधिष्ठानं सर्वदा आत्मैव।
अनात्मनि आत्माध्यासः इति यद्यपि उच्यते परन्तु अनात्मा अधिष्ठानम् आत्मा आरोप्यम् एवं न अनात्मनि आत्माध्यासः इति कथनस्थलेपि आत्मसंसर्गस्य अनात्मविशिष्टरूपेण आत्मन्येव अध्यासः अधिष्ठानम् आत्मा एव तावदेव प्रतीतिमादाय अस्माभिः तथा अभिलापः क्रियते आत्मनः धर्मः तत्र प्रतीयते तस्य धर्मः अत्र प्रतीयते इति कथनाय तत्र अधिष्ठानं सर्वदा आत्मैव एवं सम्यक् उक्तम् एकेन अध्यासेन एवं प्रतीतिः द्वेधा भवति एकेन अध्यासेन प्रतीतिः द्वेधा भवति अनात्मनि आत्मधर्माणां प्रतीतिः आत्मनि अनात्मधर्माणां प्रतीतिः इति कृत्वा द्वेधा अध्यासः इति उच्यते अधिष्ठानं तु एकमेव आत्मैव अस्तु तथा च पूर्वपक्षः समाप्तः एवञ्च सामग्र्यभावादेव अध्यासः मिथ्येति भवितुं युक्तम् इत्युक्ते नैव भवितुमर्हति इत्येव युक्त्या निरूप्यमाणे एवमेव यद्यपि स्यात् तथापि इति तथापि इति अग्रे अस्ति किल तस्मात् यद्यपि इति अध्याहर्तव्यं यद्यपि युष्मदस्मत्प्रत्ययगोचरयोः इति सामान्यलौकिकयुक्त्या निरूप्यमाणे एवमेव भाति तथापि इत्यारभ्य तथापि तथा न निरूपयितुं शक्यते इति अग्रे सिद्धान्तश्च वक्ष्यते तत्र उपसंहारः क्रियते पाठं कृत्वा शन्नो मित्रश्च मरुणः शन्नो भवत्वग्निः